Grahan Yajna Valyam Mune Sreshtam Jatnam Arihara Prabham Jitendriyam Jitakrodham Sada Jhana Parayanam Anandanilayam Bande Yoga Ananda Mune Saram Pranamyantyam Dinamanim Yogi Swarajivamanim Sarvajnaya Jyavalkyam Kachishyam Kachyayanam Muhim Om Vinkadeshaya Namaha Arihi Om Samiddha Anjan Kridharam Madhina Kritamagne Madhumat Pindva Manaha Vajivahan Vajinam Jatavedo Devanam Vakshipriyamasadastam Kritenanjan Sampachode Vayanam Prajanam Vajyapedo Devane Anatva Sapte Prajasadanta Svadhamasmai yajamanaya dehi Yedhyascha sivandhyascha vajinnasascha zimedhyascha sapte Agnishtva devayarvaso vissayodha Pritam vanyam vahatu jataveda Sirnam Parihas Suttari Madhushano Rukhato Prathamanam Prithivyam Deve Bhaya Yukta Madhidhissa Jodha Asyonam Krimvana Suvideta Dhatu Eta Uvas Subhaga Vishwaro Pati Vakshu Vishwasane kavashasumbhamana dvaro devi suprayana bhavanto Antara mitra varo najaram demukai yajnana madhisam vidane Ushasa avagya suhiranne Yayona iha sadayami Prachamavakya sarathina suvarna Devau pasyantau bhuvana nivishna Apiprayantodana vamimana hodana Jyotya pratisha disanta Vityem no bharati vattu yagyagya saraswati saharudrir na avide Ilopahuta vaso bhissa yodha yagyam no devi ramrute rudhatta Tvashta viran devaka manjajanat tvashta darva Jayata Asuraswa Tvartelam Vishwambhuvananjajana Bhavo Kartara Mihayakshi Hotaha Aswa Dhritenatmanya Samatta Upadeva Ritu Sappachayetu Vanaspatir Deva Lokam Prajanan Nagnina Havya Swadhidani Vakshate Prajapate Stapasama Vridhana Sadyo Jalo Jadhije Yajnyamagne Swaha Akritena Hamisha Puroka Yari Sadhya Viradanto
देवाः केतं कृण्वन्ना केतवे पेशो मल्या अपेशसे समुषद्भिरजायताः जीमो तस्येव भवति प्रतीकैयद्धर्मीयाति समदाभुपस्थे अपना विद्धया तन्वा जयत्वज्ञ सत्त्वा वर्माणो महिमापि भर्तो धन्वा नागा धन्वा नागिञ्जाये मधन्वा नातीव्रा समदो जयेम धनुःशत्रोरपकामङ्क्रणाति धन्वा ना सर्वा प्रदिशो जयेम ते आचरन्ति समाने वयोषा मा देव पुत्रं बिभृतामुपस्थे अपशत्रोन् विद्यताज्ञ संविधाने आग्ने इमे विस्फुरन्ति अमित्रान् वक्षन्ति वेदागानि गन्ति कर्मम् प्रियग्रन्थसखायं परिषस्व जाना योषेवसिन्ते मितताधिधन्वञ्जायज्ञसमाने पारयन्ति अहीरिव भोगैः पर्येति बाहुञ्जाया वेदिं पारिबाधमानः अस्तज्ञो विश्वामयुनानि विद्वान् पुमान् पुमाग्सम्परि पातु विश्वता बह्वीनां पिता बहुरश्च पुत्रश्चिष्टाकर्णोति समाना भगत्या युधिः सङ्गा प्रदानाश्च सर्वा पृष्ठे निनद्धो जयति प्रसूतः सुवर्णं वस्ते ब्रुवस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता यत्र नरस्सन्तमिद्रवन्ति तत्रास्मभ्यमिगामः शर्मा यज्ञसन् वनस्पतेर्वीर्वङ्गोहि भूया अस्मत्साखा प्रजराणः सुवीराः गोभिः सन्नद्धो असि वीरयस्वास्थाता ते जयतु ये त्वानि रथे तिष्ठन् नयति वाजिनः पुरो यत्र यत्र कामयाते सुषारथिः अभीषोणां महिमानं पनायत मनः पश्चादनो यच्छन्ति रश्मयाः आजङ्घन्ति सान्वेदां जघना उपाजिघ्नते अश्वाजने प्रचेतसो समत्सूचोदया उपश्वासय पृथिवी मुदज्ञां पुरुत्रादेः मनुतां विष्ठितं जगात् सदुन्दुभे सजोरिन्द्रेण देवै दूरा दयीयो अपासे धशत्रून् यदक्रन्द प्रथमं जायमान उद्यं समुद्रानुतवापुरेशात् सेनस्य भक्षारिणस्य बाहूपस्तुभ्यं मही जातन्ते अर्वन् यमेन रत्तं तृतयेन वायुनगिन्द्रायेण प्रथमो अध्यातिष्ठते गन्धर्वा
अस्य रसनामागृह्णासुराजस्वम्बसवो निरादृष्टा असि यमो अस्यावित्यो अर्हन्नसि त्रितो मुह्येन व्रतेन असि सोमेन समया विवृत्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि त आहुर्दिवि बन्धनानि त्रेण्यप्सु त्रेण्यन्तः समुद्रे उदेवमेव रुणच्छन् सर्वन्यत्रात आहुः परमञ्जनित्रम् इमा देवाजिन्नवमार्जनानि मा सभानाग्निर्निधाना अत्रा ते रुद्रासना पश्य ऋतस्य या विरक्षन्ति गोपाः आत्मानम् ते मनसा पतयन्तं पतङ्गम् शिरा अपश्यं पतिभिः सुगेभिरवेणुभिर्येहमानं पतत्री अत्रा ते रूपमुत्तममापश्यन्येशमानमिष आपदे गोः यदा ते मत्तो अनुभोगमानलादिग्रजिष्ठमोषा धीरदीगः अनक्तारथो अनुमर्यो अर्वन्ननुगामोऽनुभगः कनीनाम् अनुरादासस्तव सख्यमेयनो देवा मामिरे वीर्यम् हिरण्यशृङ्गो यो अस्य पादामनोजवा अवरविन्द्र आसीत् देवा इदस्य विरज्यमायन्यो अर्वन्तं प्रथमो अद्य तिष्ठते ीर्मान्दासिलीकमध्यमासः सग्रशोराणासो दिव्यासो अत्याः अग्रसायी वस्त्रेणिसो यातन्ते दिव्यमध्यमस्वाः तव शरीरं पतयिष्णर्वन्तव चित्तं माता इव धीमान् तव शृङ्गानिविष्ठिता पुरत्रारण्येषु गर्भूराणाचरन्ति उपप्रादाक्षसानं वाजर्वा देवद्री चामनासादी ध्यानः अज पुरो नीयतेनाभिरस्यानो पश्चाद्गमयोयन्ति देवाः उपप्रागाः परमयत्सदस्थमर्वा अच्छा पितरं मातरं च अद्या देवाञ्जुष्टा तमो हि गम्या अथाशास्ते दासु सेवार्याणि सविद्वा अद्य मनोषो दुरोणे देवो देवान्यासि गाधवेदः आजवः मित्रमहश्चिकित्वा द्वन्द्वोतः कविरासि प्रचेताः तनो न पापथर्तस्य यान्मध्वा समञ्जन् स्वादया शुजिह्वा मन्मानिधिविरुतयज्ञवृन्दन्ते वत्रा च कृणह्यध्वरन्नाः नरा
सग्रसस्य महिमानामेषामुपस्तोषाम यजतस्य यज्ञैः ये शुक्रकावश्रुतायो धियन्ता स्वदन्ति देवा उभयानि हव्या आयुक्वा नवीर्यो वन्द्यश्चायाज्ञे वसुभिः सजोषा यस्यग्रहोता यजीयान्यक्षीषितो यजीयान् प्राचीनं बर्हिः प्रदिशा पृथिव्यामस्तो रस्यावृज्यते अग्रे अह्नाम् यप्रथे वितरं वरीयो देवेभ्यो अधीतये स्योनम् व्यजस्वीरर्विया विश्रायन्तां पतिभ्यो न जनाय शुम्भमानाः देवीर्द्वारो बृहदीर्विश्वमिन्ना देवेभ्यो भवत सुप्रायणाः आशुष्वयन्ति यजते उपागे सनतान्योनौ दिव्ये योषाने बृहति सुरुग्ने अतिश्रियज्ञशुक्रपि सन्दधाने दैव्या होतारा प्रथमा सुवाचामिमाना यज्ञं मनोषो यजध्यै प्रचोदयन्ता विदधे सुकालो प्राजीवं ज्योतिप्रदिशा दिशन्ता आनो यज्ञं भारति तूया मे पिला मनुष्यचेतयन्ति विश्व देवेर्भरिगिरेदग्रस्यो नग्नसरस्वती स्वपादः सदन्तो य इमे द्यावा पृथिवी जनित्रे रूपैरपि ग्रस भुवनानि विश्वा तमद्यवो गर्हितो यजीयान् देवं त्वष्टारमिह यक्षिविद्वान् उपावासृजत्मन्या समञ्जन् देवानां पाथार्तुथा विग्रहि वनस्पतिः समिता देवो अग्निस्वदम् हव्यं मधुना घृतेन सद्यो जातो व्यामिमीत यज्ञमग्निर्देवानामभवत्पुरोगा अस्य होतु प्रतिश्रुतस्या वाचि स्वाहा कृतज्ञ अविरादन्तु देवा अग्नये वायत्रायत्रिवृगेनाथन्दरायाष्टाकापाल इन्द्रायत्रैतोभाय पञ्चदशाय बार्हतायैकादशकपालो विश्वेभ्यो देवेभ्यो जागतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानट्टभाभ्यामेकविघ्नेशाभ्याम् वै राजाभ्याम् पयस्या बृहस्पतायेतायत्रिणवायसात्पराय चरुसावित्रौष्णीहाय त्रयस्त्रिज्ञेशाय रैवताय द्वादशकपालप्राजापत्यै चरुरदित्यै विष्णोपत्नी चरुरग्नये वै स्वानराय द्वादशकपालो नो मत् अष्टाकपालः आ श्रेयकृष्णग
ग्रीवसारस्वती मेधि बभ्रस्तौ पौर्णश्यामश्चेति पृष्ठो बाह्यस्पत्य शिल्पो वैश्वदेवः ऐन्द्रो अरुणो मारुतकल्मष ऐन्द्राग्नसग्गहीतो धोरामस्सावित्रो वा अरुणकृष्णयेकाधिति पापे त्वा अग्नयेनीकवते रोहिताञ्जिरनद्वानधोरामौ सावित्रौ पौष्णौ राजतनाभिवैश्वदेवौ विसङ्गौ दोपरौ मारुतकल्माषाग्नेयकृष्णो यस्सारस्वती मेरीवा अस्याय राजोदमा मरित्रा अर्चद्धो मासो अग्नयः पावका स्वात्रासो भुरण्यवो वनर्षदो वायवो न सोमा हरायो धूमके तवो माता उपद्यवी यतं देवृथाग्नयाः यजानो मित्रावरुणा यजा देवा ऋतं बृहते अग्नेयक्षिस्वन्दमम् युक्ष्वाहिरे बहुता माव अस्वाव अग्नेरथीरिवा निहोता पूर्यसदः स्वेभिरोरथस्वर्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्यां भवति स्वधावान् शुक्रो अन्यस्यां ददृशे सुवर्चा अयमिह प्रथमो धायि धातृभिर्हाता यजिष्ठो अध्वरेष्वीभ्यः यमप्रावानो भृगावो विदुर्चर्वणेषु मित्रं विभ्वं विसेविषे त्रीणि सदा त्रिसहस्राण्यज्ञं त्रिज्ञसच्चा देवानवाचासपर्यन् औक्षं हृदैरस्त्रेण बर्हिरस्मा आविद्धोदारण्यासादयन्त मूर्धानं दिवो आरतिं पृथिव्या वैश्वानरमृत आजातमग्निम् कविज्ञसम्राजमतिथिञ्जनानामासन्नापात्रम् जनयन्त देवाः अग्निर्वृत्राणि जङ्घनद्रविणस्युर्विपन्यया समिद्धः शुक्राहूतः विश्वेभिः सौम्यं मध्वग्न इन्द्रेण वायुना पिबामित्रस्य धामाभिः आयदिषे नृपतिन्द्रे जानत्सुनिरेतो निषिक्तं जोरभिगे अग्निसर्धमनवध्ययुवानग्रस्वाध्यं जनयत्सुदयच्च अग्ने सर्धमघे सौभागाय तवद्युम्नान्युत्तमानि सन्तु सञ्जास्पत्यज्ञसुयममाग्रोरश्वशत्रूयतामभिदिष्ठा महाग्नसि त्वाग्नहि मन्द्रतममर्कशोकैर्वा ब्रुमहे महीनस्रोष्यग्ने
Indranatvasavasadevata Vayum Pranandi Akasa Dhritama Tve Agne Swahuta Priyasas Santu Suraya Yantaro Ye Maghava Nojana Namurvangayam Dagonam Sudhisutkanna vanne bhardevairagne sayava bhihi Asidantu vargishi mitra rayama prakaryavano adbharam Vishve shamaditir yagniyanam Vishve shamaditir manushanam Agnir Deva Namava Avrnana Sumriko Bhavadu Jata Veda Maho Agne Samidhanasya Sarmanyana Gamitre Varune Swastaye Shrethe Asyama Sarvito Savimanidat Deva Namavo Adhyabhrinimahe Apaschit Pipyastaryo Nagavo Rakshan Ratanjaritarasta Indra Yahi Vayurna Niyuto Yo Achatvagyahe Dibhirdaya Sepi Vajahan Gava Upavata Vatam Mahi Yajnasya Rapsuda Ubhakarna Hiranyaya Yadadya Sura Uditena Gamitra Arhyama Suvati Savita Bhakaha Asute Sintatasri Yajnara Dasyara Bhishriyam Rasadadhita Vrhapam Tam Pratnathayam Venascho Dayate Atishthan Tam Parivishve Abhushan Suryo Anashtadri Svarodihi Mahatatvritna Asurasya Nama Visvarupo Amrita Nitasthau Pravo Mahe Mandamanayam Dhasurcha Visvanaraya Visvabhuve Indrasya Yasya Sumakagya Saho Mahisravo Rumnancharoda Sisa Paryata Brihanni Dithmaye Shambhuri Sastam Prithaswaro Ye Shamindro Yuvasakha Indre Himatsyandha Svavishve Vishwama Parvabhi Mahau Abhitti Rojasa Indra Vritrama Vrna Sardhani Tiprahmayina Mamina Dvarpani Vihi Ahan Yajna Samusha Dhagvane Shvavirdhena Arna Dhramyana Kutastvan Indra Mahina Sanneko Yasi Sattpate Kinta Yitha Samrachase Samarana Subhane Rvoche Stanno Haribo Yatte Asme Mahau Indra Yagoja Sakadajana Stali Rasi Kadajana Prayuchasi Adatta Indraya Vahpanam Dabhiya Urvam Goman Tantritsane Sakrasvaye Puru Putra Mahigya Sahasra Dharam Vriha
दधीन्दु दक्षन् इमां ते धियं प्रभारे महो महीमस्य स्तोत्रे धिषणायत्ता आनजे तमुत्सवेज प्रसवेज सा सहिमिन्द्रं देवा सश्वासामरन्नो विभ्रात् बृहद्वीपतो सौम्यमध्वायुद्दधद्यज्ञपादा अविकृतम् वाता ज्योतो यो अभिरक्षादित्मना प्रजा पुपोषपुरुधा विराजति उदुत्यं जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यम् केना पावकदक्षासाभुरण्यं तञ्जनाव अनु त्वं वारुणपश्यासि दैव्या अध्वर्यो आगतज्ञरथेन सूर्यत्वजा मध्वा यज्ञसमञ्जाथे तं प्रत्नसायलं मेनश्चोदयच्चित्रं देवानाम् आनयिलाभिर्विकथे सुतस्ति विश्वानारसविता देवयेतु अपि यथा युवानो मत्सधा नो विश्वं जगादपि पित्वे मानीषा यद्रत्यगच्छा वृत्रगन्नुतगा अभिसूर्या सर्वं तदिन्द्रदेवसे तरणविश्वदर्शतो ज्योतिष्कृतासि सूर्या विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्माहित्वं मध्याकर्तोर्विदातज्ञसंज्ञाभारा यदेतयुक्तहरिदस्सहस्रादात्रात्रीवादस्तनुतिः किमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्दमन्यदृषादस्य वाजः कृष्णमन्यद्धरितः सम्भारन्ति ब्रह्महासि सूर्यबलादित्यमहासि महस्ते सतो माहिमापानस्य ते धादेव महा आसि वत्सूर्यश्रवसा महा आसि सत्रादेव महा आसि मन्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायं दैव सूर्यं विश्वेदिन्द्रस्य भक्षता वसूनि जाते जनामान ओजासा प्रतिभागन्नदीधिमा अद्यादेवा उदिता सूर्यस्य निरग्निहासप्रदान्यवद्यात् तन्नो मित्रो वरुणो वामहन्तामदेति सिन्धुपृथिवी उदद्योः आकृष्णे नरजा सावर्तमानो निवेशयन्नमृतं मत्यं च हिरण्ययेन सविता रथेन देवो यादिभुवानानि पश्यन् प्रभावृते सुप्रया बर्हिरे क्षामा विश्वती बभीरीटय्याते विषामक्तो ऋषः पूर्वहोतौ वायुपूषा स्वस्तये नियुत्वा
Indravayu Brihaspatim Mitragnim Bhushanam Bhagam Adityan Marutam Ganam Varuna Pravita Bhuvan Mitra Vishwabhirudibhih Karadana Suradhasa Adhina Indraisham Vishnasa Jatyanam Itamaruto Ashwina Tam Pratnathayam Venascho Adayatye Devasa Anayila Bhirvishve Vishomyam Madhoma Sasharshani Dhritaha Agna Indra Varuna Mitra Deva Sardha Prayanta Marutota Vishna Ubhana Satya Rudra Adhakna Pusha Bhagasaraswati Jushanta Indra Agni Mitra Varuna Ditigga Swaprithivim Yam Maruta Parvatau Apaha Uve Vitnam Bhoranam Brahma Naspatim Bhaganna Sagya Sagya Savitara Mutaye Asme Rudra Mehana Parvata Sovrutra Hatye Parahutau Sajosha Yashragya Sade Tumate Dhayi Vajra Indra Chetha Asmau Avantu Deva Arvancho Adhya Bhavataya Jatra Ahohar Dhibaya Mano Gyeyam Tradhan Ma Deva Nijuro Vrikasyatra Dhan Karta Java Pado Yajatra Vishve Adhya Maruto Vishva Bhuti Vishve Bhavan Raknaya Samidha Vishve Na Deva Avasaga Mantu Vishva Mastukravinam Vajo Asme Vishve Deva Srinute Magya Havam Meye Antarikshaya Upadya Vishta Ye Agni Jishva Utavaya Jatra Asadya Smin Parvishi Madaya Dham Deve Bhyo Hipra Thamai Yajniye Bhyo Vrtatvagya Suvasi Bhagamuttamam Adhidhamanagya Savitaryor Nusheno Chinaji Vitamanushebhya Pravayu Machya Brihati Manisha Brihagrayam Vishwala Pragyaratapra Yudhagya Amani Yudhapadya Manakravi Kavimiyakshasi Prayajyo Indravayu Ime Suta Upaprayo Bhiragatam Indavova Musantihi Mitravyahu Vephutadaksham Varunanjari Sadasam Dhyam Kripati Gnasadhanta Dasra Yuvaka Vassutana Satya Vritta Vargishah Aya Adagya Rudra Vartani Tam Pratnathayam Venascho Dayate Vidajyati Sarama Rukna Madrer Mahipatah Purvyagya Sadhyakah Agranaya Subadhyakshara Namacharavam Prathamajanatika
ते नहि स्पसमवीरन्नन्यमस्माद्वैश्वानरात्मोरयेतारमग्ने ये मे नमृधन्नमृता अमृत्यं वै स्वानरं शैत्राजित्याय देवाः उग्रावी घनिनामृधा इन्द्राग्निहवामहे तानोऽमृलात ईदृशे उपास्मै गायता नरः पवमानायेन्दवे अभिदेवा यक्षसे ये त्वाहिहत्ये मघवन्नवर्धन्येषां भरे हरिवो ये गयिष्ठौ ये त्वा नूनमानुमदन्ति विप्राप्येन्द्रसोमग्निसगणमरुद्भिः जनिष्ठा उग्रसहसे तुराय मन्द्रवोदिष्टो बहुलाभिमानः अवर्धन्निन्द्रम् मरुतश्चिदत्रा माता यद्वीरम् दधनग्निष्ठा आतो न इन्द्रवृत्रहन्नस्माकमर्धमागहि महान् महीभिरोतिभिः त्वमिन्द्रप्रोतिष्वभिविश्वासि स्पृधाः असस्तिह जनिता विश्वतूरसि त्वम् दोर्यकरुष्यतः अनो ते सुष्मन् दुरयम् तमीयतो क्षोणीषि सुन्न मातरा विश्वास्ते स्पृधश्नथयन्तमन्यवे वृत्रयन्द्रतूर्वासी अदभ्येभिर्नाम् प्रत्येति सुन्नमादित्या सो भवता मृळयन्ताः आभोर्वाजी सुमतिर्वा विद्यादग्नेहोच्छिद्यावारिभो वित्तराजात् अदब्धेभिः सवितपायुभिष्वग्शिवेभिरद्यपरिपाहिनो गयम् हिरण्यजग्वः सुविताय नव्यासे रक्षामाघसग्सदा प्रवीरया सुचायो दध्रिरे वामध्वर्युभिर्मधो मन्दः सुता सह महावायो नियतो यच्छापि वा सुतस्यान्धासो मदाय गाममुपावतामदम् महीयज्ञस्य रत्सुगा उभागर्णा हिरण्यया काव्यायो राजाने शुक्रत्वा यक्षस्य द्रोणे ऋषादसा सतस्थ आहोदर्यो आगतज्ञरथेन सूर्यत्वजा मध्वा यज्ञसमन्दाते तम् प्रत्नथायम् वेनश्चोदयते तिरश्चिनो विदातो रश्मिरे रामधस्विदासि दुपरिस्विदासि रेतोधा आसन् महिमाना आसन् स्वधा अवस्तात् प्रयाति परस्तात् आरोदासि अपृणदा सर्वमहज्जापय्यतेन अपसो अधारयन् सो अध्वा
Paraya Pariniyate Kavirat Yona Vaja Sataye Chano Ahitaha Ukte Bhravatrahanta Mayaman Dana Chidakira Angushaira Vivasataha Upanasso navogirasrinvan Tamratasyaye Sumrulika bhavantunaha Brahmani me matayasyagya Sutasasushma iyarte Prabhrato me adri Asa asa te pratiharyantyutye vahari vagatastano accha Anuttamake bhagavanna ennanatvava avasti devata midanaha Najaya mano rasa vena jato yami karishya kremahi pravriddha Kaliya sabhuvane sajye thayyato jajya ugrasvesha brahmaha Sadyo jajyano nirinati shatro nanuyam visve madantyumaha Ima utva puro vaso gira vardhanto yamama Pavakavarna sujayo vipaschito bhisto mairano shatra Yasyayam visva aryodasasyevadhipa arihi Tirasti darye rusame pavira vitubhye so ajyate rayihi Ayagya sahasya mrishi bhisahaskrita samudrayi vapaprathe Satyaso asya mahima grine savo yagye jobhi prarajye Adadhe bhissavita payo bhitvagna shive bhiratya paripari nogayan Hiranyajekva suvita janavya se raksha magirno Ahyashagya sarishata Hari Om Shriyakkantaya kalyana nibhaye nibhaye triyam Shri Venkata Nivasaya Shri Nivasaya